श्रीलिङ्गपुराणान्तर्गत शिवसहस्रनामस्तोत्रम् ॐ ऋषय ऊचुः कथं देवेन वैसूत देवदेवान्महेश्वरात् सुदर्शनाख्यं वैलब्धं वक्तुमर्हसि विष्णुना सूत उवाच देवानाम सुरेन्द्राणामभवच्च सुदारुणः सर्वेषामेव भूतानां विनाशकरणो महान् ते देवाश्चक्तिमुशलैः सायकैर्नतपर्वभिः प्रभिद्यमानाः कुन्तैश्च दुद्रुगुर्भयविह्वलाः पराजितास्तदा देवा देवदेवेश्वरं हरिम् प्रणीमुस्तं सुरेशानं शोकसंविघ्नमानसाः तां समीक्ष्याथ भगवान् देवदेवेश्वरो हरिः प्रणिपत्यस्थितां देवानिदं वचनमब्रवीत् वत्साः किमिति वै देवाश्च्युतालङ्कारविक्रमाः समागताः ससन्तापा वक्तुमर्हथ सुव्रताः तस्य तद्वचनं श्रुत्वा तथा भूताः सुरोत्तमाः प्रणम्याहुर्यथा वृत्तं देवदेवाय विष्णवे भगवन् देवदेवेश विष्णो जिष्णो जनार्दन दानवैः पीडिताः सर्वे वयं शरणमागताः त्वमेव देवदेवेश गतिर्नः पुरुषोत्तमा त्वमेव परमात्मा हि त्वं पिता जगतामपि त्वमेव भर्ता हर्ता च भोक्ता दाता जनार्दन हन्तुमर्हसि तस्मात् त्वं दानवान् दानवार्दन दैत्याश्च वैष्णवैर्ब्राह्मैरौद्र्यैर्याम्यैः सुदारुणैः कौबेरश्चैव सौम्यैश्च नैऋत्यैर्वारुणैर्दृढैः वायव्यैश्च तथा ज्ञेयैरैशानैर्वार्षिकैः शुभैः सौरैरौद्रैस्तथा भीमैकम्पनैर्जृम्भणैर्दृढैः अवध्यावरलाभात्ते सर्वे वारिजलोचना सूर्यमण्डलसम्भूतं त्वदीयं चक्रमुद्यतम् कुण्ठितं हि दधीचेन चावनेन जगद्गुरो दण्डं शार्ङ्गं तवास्त्रं च लब्धं दैत्यैः प्रसादतः पुरा जलन्धरं हन्तुं निर्मितं त्रिपुरारिणा रथाङ्गं सुशितं घोरं तेन तान् हन्तुमर्हसि तस्मात्तेन निहन्तव्या नान्यैः शस्त्रशतैरपि ततो निशम्य तेषां वै वचनं वारिजे क्षणः वाचस्पतिमुखानाः स हरिश्चक्रभृत्स्वयम् श्रीविष्णुरुवाच भो भो देवा महादेवं सर्वैर्देवैः सनातनैः सम्प्राप्य साम्प्रतं सर्वं करिष्यामि दिवौकसां देवा जलन्धरं हन्तुं निर्मितं हि पुरारिणा लब्ध्वा रथाङ्गं तेनैव निहत्य च महासुरान् सर्वान् दुन्दुमुखान् दैत्यान् अष्टषष्टिशतान् सुरान् सबान्धवान् क्षणादेव युष्मान् संतारयाम्यहम्
सूत उवाच एवमुक्त्वा सुरश्रेष्ठान् सुरश्रेष्ठमनुस्मरन् सुरश्रेष्ठस्तदाश्रेष्ठं पूजयामास शंकरं लिंगं स्थाप्य यथान्यायं हिमवच्छिखरे शुभे मेरुपर्वतसंकाशं निर्मितं विश्वकर्मणा त्वरिताख्येन रुद्रेण रौद्रेण च जनार्दनः स्नाप्य संपूज्य गंधाद्यैर्ज्वालाकारं मनोरमं तुष्टावच तदा रुद्रं संपूज्याग्नौ प्रणम्य च देवं नाम्नां सहस्रेण भवाद्येन यथाक्रमम् पूजयामास च शिवं प्रणवाद्यं नमोऽन्तकम् देवं नाम्नां सहस्रेण भवाद्येन महेश्वरम् प्रतिनामस पद्मेन पूजयामास शंकरम् अग्नौ च नामभिर्देवं भवाद्यै समिदादिभिः स्वाहान्तैर्विधिवद्धुक्त्वा प्रत्येकमयुतं प्रभुं तुष्टावच पुनः शंभुं भवाद्यैर्भवमीश्वरम् श्रीविष्णुरुवाच भवः शिवो हरो रुद्रः पुरुषः पद्मलोचना अर्थितव्यः सदाचारः सर्वशम्भुर्महेश्वरः ईश्वरस्थाणुरीशानः सहस्राक्षः सहस्रपात् वरीयान्वरदो वन्द्यः शङ्करः परमेश्वरः गङ्गाधरः शूलधरः परार्थैकप्रयोजनः सर्वज्ञः सर्वदेवादिगिरिधन्वा जटाधरः चन्द्रापीडश्चन्द्रमौलिर्विद्वान् विश्वामरेश्वरः वेदान्तसारसन्दोहः कपालीनीललोहितः ध्यानाधारोपरिच्छेद्यो गौरीभर्ता गणेश्वरः अष्टमूर्तिर्विश्वमूर्तिस्त्रिवर्गस्वर्गसाधनः ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पाण्डुः परिदृढो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिरन्तरः सर्वप्रणयसंवादी वृषाङ्को वृषवाहनः ईशः पिनाकी खट्वाङ्गी चित्रवेशश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्माङ्गहृज्जटी कालकालः कृत्तिवासाः सुभगः प्रणवात्मकः उन्मत्तवेशश्चक्षुष्यो दुर्वासास्मरशासनः दृढायुधस्कन्दगुरुः परमेष्ठी परायणः अनादिमध्यनिधनो गिरिशो गिरिबान्धवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमोत्तमः सामान्यदेवः कोदण्डी नीलकण्ठः परश्वधी विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मकर्माक्षमः क्षेत्रं भगवान् भगनेत्रभित् उग्रः पशुपतिस्तारक्षप्रियभक्तः प्रियं वदः दाता दयाकरो दक्षः कपर्दी कामशासनः श्मशाननिलयः सूक्ष्मश्मशानस्थो महेश्वरः लोककर्ता भूतपतिर्महाकर्ता महौषधी उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिश्चुद्धात्मा सोमसोमरतः सुखी
सोमपो मृतपस्सोमो महानीतिर्महामतिः अजातशत्रुरालोकस्संभाव्यो हव्यवाहनः लोकाकारो वेदकारः सूत्रकारः सनातनः महर्षिः कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः। पिनाकपाणिभूदेवः स्वस्ति दस्वस्ति कृत्सदा त्रिधामा सौभगः शर्वः सर्वङ्गः सर्वगोचरः ब्रह्मधृग्विश्वसृक्स्वर्गः कर्णिकारः प्रियः कविः शाखो विशाखो गोशाखः शिवो नैकः क्रतुः समः गङ्गाप्लवोदको भावः सकलस्थपतिस्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकार्यश्च सुकीर्तिश्रिन्न संशयः। कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्मप्रियो भस्मशायी कामी कान्तः कृतागमः समायुक्तो निवृत्तात्मा धर्मयुक्तः सदाशिवः चतुर्मुखश्चतुर्बाहुर्दुरावासो दुरासदः दुर्गमो दुर्लभो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभाङ्गो लोकसारङ्गो जगदीशोऽमृताशनः भस्मशुद्धिकरो मेरुरोजस्वी शुद्धविग्रहः हिरण्यरेतास्तरणिर्मरीचिर्महिमालयः महाह्रदो महागर्भः सिद्धवृन्दारवन्दितः व्याघ्रचर्मधरो व्याली महाभूतो महानिधिः अमृताङ्गो मृतवपुः पञ्चयज्ञः प्रभञ्जनः। पञ्चविंशतितत्त्वज्ञः पारिजातः परावरः सुलभः सूरतः शूरो वाङ्मयैकनिधिर्निधिः वर्णाश्रमगुरुर्वर्णी शत्रुजच्छत्रुतापनः आश्रमः क्षपणः क्षामो ज्ञानवानचलाचलः प्रमाणभूतो दुर्ज्ञेयः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकरः अनन्तदृष्टिरानन्दो दण्डोदमयितादमः अभिवाद्यो महाचार्यो विश्वकर्मा विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नो जितकामोजितप्रियः कल्याणप्रकृतिः कल्प्यैः सर्वलोकप्रजापतिः। तपस्वी तारको धीमान् प्रधानप्रभुरव्ययः लोकपालोऽन्तरिहतात्मा कल्यादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियमाश्रयः चन्द्रः सूर्यः शनिः केतुर्विरामो विद्रुमच्छविः भक्तिगम्यः परं ब्रह्म मृगबाणार्पणो नघः अद्रिराजालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्माचलस्त्वष्टा माङ्गल्यो मङ्गलावृतः महातपादीर्घतपास्थविष्ठस्थविरोध्रुवः अहः संवत्सरो व्याप्तिः प्रमाणम् परमम् तपः संवत्सरकरो मन्त्रः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरस्निग्धो महारेता महाबलः
योगी योग्यो महारेतास सिद्धस सर्वादिरग्निदः वसुर्वसुमनास सत्यस सर्वपापहरोहरः अमृतशाश्वतशान्तो बाणहस्तः प्रतापवान। कमण्डलुधरोधन्वी वेदाङ्गो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनेता दुराधरः अतीन्द्रियो महामायः सर्वावासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुनर्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् सर्वहार्यमितो गतिः। बहुश्रुतो बहुमयो नियतात्मा भवोद्भवः ओजस्तेजोद्युतिकरो नर्तकः सर्वकामकः नृत्यप्रियो नृत्यनृत्यः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रः सन्मानः सारसंप्लवः युगादिकृद्युगावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टशिष्टेष्टः शरभश्शरभोधनुः अपां निधिरधिष्ठानं विजयो जयकालवित् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विरोचनः सुरगणो विद्येशो विबुधाश्रयः। बालरूपोपलोन्माथी विवर्तो गहनो गुरुः करणं कारणं कर्ता सर्वबन्धविमोचनः विद्वत्तमो वीतभयो विश्वभर्ता निशाकरः व्यवसायो व्यवस्थानस्थानदो जगदादिजः दुन्दुभो ललितो विश्वो भवात्मात्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरहा वीरभृद्विराट् वीरचूडामणिर्वेत्ता तीव्रनादो नदीधरः अज्ञाधारस्त्रिशूली च शिपिविष्टः शिवालयः वालखिल्यो महाचापस्तिग्मांशुर्निधिरव्ययः अभिरामः सुशरणः सुब्रह्मण्यः सुधापतिः मघवान् कौशिको गोमान् विश्रामः सर्वनाशनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृत्। अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थः परमयः शम्भुरो व्याघ्रकोनलः रुचिर्वररुचिर्वन्द्यो वाचस्पतिरहर्पतिः रविर्विरोचनस्कन्धः शास्ता वैवस्वतो जनः युक्तिरुन्नतकीर्तिश्च शान्तरागः पराजयः कैलासपतिकामारिः सविता रविलोचनः विद्वत्तमो वीतभयो विश्वहर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवा विश्वसहोध्येयो दुःस्वप्ननाशनः उत्तारको दुष्कृतिः दुर्धर्षो दुःसहोभयः अनादिर्भूर्भुवो लक्ष्मीः किरीटत्रिदशाधिपः विश्वगोप्ता विश्वभर्ता सुधीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमान् नीतिमान्नयः
विशिष्टः काश्यपो भानुर्भीमो भीमपराक्रमः। प्रणवः सप्तधाचारो महाकायो महाधनुः जन्माधिपो महादेवः सकलागमपारगः तत्त्वा तत्त्वविवेकात्मा विभूष्णुर्भूतिभूषणः ऋषिर्ब्राह्मणविज्जिष्णुर्जन्ममृत्युजरातिगः यज्ञो यज्ञपतिर्यज्वा यज्ञान्तो मोघविक्रमः महेन्द्रो दुर्भरस्सेनी यज्ञाङ्गो यज्ञवाहनः पञ्चब्रह्मसमुत्पत्तिर्विश्वेशो विमलोदयः। आत्मयोनिरनाद्यं तो षड्विंशत्सप्तलोकधृक् गायत्रीवल्लभः प्रांशुर्विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुः अमोघोरिष्टमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिरनुज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुशास्त्रनेत्रस्त्रयीतनुः ज्ञानस्कन्धो महाज्ञानी निरुत्पत्तिरुपप्लवः भगो विवस्वानादित्यो योगाचार्यो बृहस्पतिः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः। नक्षत्रमाली राकेशः साधिष्ठानषडाश्रयः पवित्रपाणिः पापारिर्मणिपूरो मनोगतिः हृत्पुण्डरीकमासीनः शुक्लः शान्तो वृषाकपी विष्णुर्ग्रहपतिः कृष्णः समर्थो नर्थनाशनः अधर्मशत्रुरक्षय्यः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषि सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान्नानाभूतधरोध्वनिः अरोगो नियमाध्यक्षो विश्वामित्रो द्विजोत्तमः बृहज्ज्योतिःसुधामा च महाज्योतिरनुत्तमः मातामहो मातरिष्वानभस्वान्नागहारधृक् पुलस्त्यः पुलहोऽगस्त्यो जातकर्णः पराशरः। निरावरणधर्मज्ञो विरिञ्चो विष्टरश्रवाः आत्मभूरनिरुद्धोऽत्रिज्ञानमूर्तिर्महायशाः लोकचूडामणिर्वीरश्चण्डसत्यपराक्रमः व्यालकल्पो महाकल्पो महावृक्षः कलाधरः अलङ्करिष्णुस्त्वचलो रोचिष्णुर्विक्रमोत्तमः अशुशब्दपतिर्वेगी प्लवनशिखिसारथिः असंसृष्टोऽतिथिःशक्रः प्रमाथी पापनाशनः वसुश्रवाः कव्यवाहः प्रतप्तो विश्वभोजनः जर्यो जराधिशमनो लोहितश्च तनूनपात् वृषदश्वो नभो योनिः सुप्रतीकस्तमिस्रः। निदाघस्तपनो मेघः पक्षः परपुरञ्जयः मुखानिलः सुनिष्पन्नः सुरभिः शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अङ्गिरामुनिरात्रेयो विमलो विश्ववाहनः पावनः पुरुजिच्छक्रस्त्रिविद्यो नरवाहनः
मनोबुद्धिरहंकारः क्षेत्रज्ञः क्षेत्रपालकः तेजो निधिरार्ज्ञाननिधिर्विपाको विघ्नकारकः अधरोऽनुत्तरो ज्ञेयो ज्येष्ठो निःश्रेयसालयः शैलो नगस्तनुर्दोहो दानवारिररिन्दमः चारुधीर्जनकश्चारुविशल्यो लोकशल्यकृत् चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः। आम्नायोऽथ स माम्नायस्तीर्थदेवशिवालयः आम्नायोऽथ स माम्नायस्तीर्थदेवशिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्वाहको न्यायो न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डो विरूपो विकृतो दण्डी दान्तो गुणोत्तमः पिङ्गलाक्षोऽथ हर्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकभृत् पद्मासनः परं ज्योतिः परावरफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः। परावरङ्गो बीजेशः सुमुखः सुमुहास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरमहाश्रयः देवाधिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो दिव्यो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवः ईड्योनीशसुरव्याघ्रो देवसिंहो दिवाकरः विबुधाग्रवरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञाननरतश्रीमान् शिखिश्रीपर्वतप्रियः जयस्तम्भो विशिष्टम्भो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्दीश्वरो नग्नो नग्नं व्रतधरः शुचिः। लिङ्गाध्यक्षः सुराध्यक्षो युगाध्यक्षो युगावहः स्ववशः सवशः स्वर्गस्वरस्वरमयस्वनः बीजाध्यक्षो बीजकर्ता धनकृद्धर्मवर्धनः दम्भो दम्भो महादम्भः सर्वभूतमहेश्वरः श्मशाननिलयस्तिष्यः सेतुरप्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्वेषी विष्णुकन्धरपातनः पीतदोषोऽक्षयगुणो दक्षारिः पूषदन्तहृत् दूर्झटः कण्डपरशुः सकलो निष्कलो नघः। आधारः सकलाधारः पाण्डुराभो मृडो नटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सामगेयः प्रियकरः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रियः सद्गतिः सत्कृतिः सक्तः कालकण्ठः कलाधरः मानी मान्यो महाकालः सद्भूतिः सत्परायणः चन्द्रसञ्जीवनः शास्ता लोकगूढोमराधिपः
लोकबन्धुर्लोकनाथः कृतज्ञः कृतिभूषणः अनपायक्षरः कान्तः सर्वशास्त्रभृताम्बरः तेजोमयोद्युतिधरो लोकमायोऽग्रणीरणुः शुचिस्मितः प्रसन्नात्मा दुर्जयो दुरतिक्रमः। ज्योतिर्मयो निराकारो जगन्नाथो जलेश्वरः तुम्बवीणीमहाकायो विशोकशोकनाशनः त्रिलोकात्मा त्रिलोकेशः शुद्धः शुद्धिरथाक्षजः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः वरशीलो वरतुलो मानो मानधनोमयः ब्रह्मा विष्णुः प्रजापालो हंसो हंसगतिर्यमः वेधा धाता विधाता च अत्ता हर्ता चतुर्मुखः। कैलासशिखरावासी सर्वावासी सताङ्गतिः हिरण्यगर्भो हरिणः पुरुषः पूर्वजः पिता भूतालयो भूतपतिर्भूतिदो भुवनेश्वरः संयोगी योगविद्ब्रह्मा ब्रह्मण्यो ब्राह्मणप्रियः देवप्रियो देवनाथो देवज्ञो देवचिन्तकः विषमाक्षः कलाध्यक्षो वृषाङ्को वृषवर्धनः निर्मदो निरहङ्कारो निर्मोहो निरुपद्रवः दर्पः दर्पितो दृप्तः सर्वर्तुपरिवर्तकः सप्तजिह्वः सहस्रार्चिस्निग्धः प्रकृतिदक्षिणः भूतभव्यभवन्नाथः प्रभवो भ्रान्तिनाशनः अर्थोऽनर्थो महाकोशः परकार्यैकपण्डितः निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्त्विकः सत्यकीर्तिस्तम्भकृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्मकृत्। सुप्रीतः सुमुखः सूक्ष्मः सुकरो दक्षिणो नलः स्कन्धस्कन्धधरो धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसहो विदग्धः सर्ववाहनः अधृतः स्वधृतः साध्यः पूर्तमूर्तिर्यशोधरः वराहशृङ्गधृग्वायुर्बलवानेकनायकः श्रुतिप्रकाशश्रुतिमानेकबन्धुरनेकधृक् श्रीवल्लभशिवारम्भः शान्तभद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी कलावपुः सत्यव्रतमहात्यागी निष्ठाशान्तिपरायणः परार्थवृत्तिर्वरदो विविक्तश्रुतिसागरः अनिर्विण्डो गुणग्राही कलङ्काङ्कः कलङ्कः। स्वभावरुद्रो मध्यस्थः शत्रुघ्नो मध्यनाशकः शिखण्डी कवची शूली चण्डी मुण्डी च कुण्डली मेखली कवची खड्गी मायी संसारसारथिः अमृत्युः सर्वदृक्सिंहस्तेजो राशिर्महामणिः असङ्ख्येयो प्रमेयात्मा वीर्यवान् कार्यकोविदः वेद्यो वेदार्थविद्गोप्ता सर्वाचारो मुनीश्वरः अनुत्तमो दुराधर्षो मधुरः प्रियदर्शनः
सुरेशशरणं सर्वशब्दब्रह्मसताङ्गतिः कालभक्षः कलङ्कारिः कङ्कणीकृतवासुकिः। महेश्वासो महीभर्ता निष्कलङ्को विशृङ्खलः द्युमणिस्तरनिर्धन्यः सिद्धिदः सिद्धिसाधनः निवृत्तः संवृतःशिल्पो व्यूढो रस्को महाभुजः एकज्योतिर्निरातङ्को नरो नारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः स्तव्यस्तव प्रियस्तोता व्यासमूर्तिरनाकुलः निरवद्यपदोपायो विद्याराशिरविक्रमः प्रशान्तबुद्धिरक्षुद्रः क्षुद्रहानित्यसुन्दरः धैर्याग्र्यधुर्योधात्रीशशाकल्यः शर्वरीपतिः परमार्थगुरुर्दृष्टिर्गुरुराश्रितवत्सलः रसोरसज्ञः सर्वज्ञः सर्वसत्त्वावलम्बनः। सूत उवाच एवं नाम्नां सहस्रेण तुष्टाव वृषभध्वजं स्नापयामास च विभुः पूजयामास पङ्कजैः परीक्षार्थं हरेः पूजा कमलेषु महेश्वरः गोपयामास कमलं तदैकं भुवनेश्वरः हृतपुष्पो हरिस्तत्र किमिदं त्वभ्यचिन्तयम् ज्ञात्वास्त्वनेत्रमुद्धृत्य सर्वसत्त्वावलम्बनम् पूजयामास भावेन नाम्ना तेन जगद्गुरुं ततस्तत्र विभुर्दृष्ट्वा तथा भूतं हरोहरिम् तस्मादवतताराशु मण्डलात् पावकस्य च कोटिभास्करसङ्काशं जटामुकुटमण्डितं ज्वालामालावृतं दिव्यं तीक्ष्णदंष्ट्रं भयङ्करम् शूलटङ्कगदाचक्रकुन्तपाशधरं हरं वरदाभयहस्तञ्च दीपिचर्मोत्तरीयकम् इत्थं भूतं तदा दृष्ट्वा भवं भस्मभूषितम् हृष्टो नमश्चकाराशु देवदेवं जनार्दनः दुद्रुवुस्तं परिक्रम्य सेन्द्रादेवास्त्रिलोचनं चचालब्रह्मभुवनं चकम्बे च वसुन्धरा ददाह तेजस्तच्छम्भोः प्रान्तं वैशतयोजनम्। अधस्ताच्चोर्ध्वतश्चैव हाहेत्यकृतभूतले तदा प्राह महादेवः प्रहसन्निव शङ्करः सम्प्रेक्ष्य प्रणयाद्विष्णुं कृताञ्जलिपुटं स्थितं ज्ञातं मयेदमधुना देवकार्यं जनार्दन सुदर्शनाख्यं चक्रं च ददामि तव शोभनम् यद्रूपं भवता दृष्टं सर्वलोकभयङ्करम् हिताय तव यत्नेन तव भावाय सुव्रता शान्तं रणाजिरे विष्णो देवानां दुःखसाधनम् शान्तस्य चास्त्रं शान्तं स्याच्छान्तेनास्त्रेण किं फलम्। शान्तस्य समरे चास्त्रं शान्तिरेव तपस्विनां योद्धुः शान्त्या बलच्छेदः परस्य बलवृद्धिदः देवरैशान्त्यैर्यद्रूपं मदीयं भावयां व्ययम् किमायुधेन कार्यं वै योद्धुं देवारिसूदन
क्षमायुधिन कार्यं वै योद्धुं देवारिसूदन अनागते व्यतीते च दौर्बल्ये स्वजनोत्करे अकालिके त्वधर्मे च अनर्थे वारिसूदन एवमुक्त्वा ददौ चक्रं सूर्यायुतसमप्रभम् नेत्रं च नेता जगतां प्रभुर्वै पद्मसन्निभम्। तदा प्रभृति तं प्राहुः पद्माक्षमिति सुव्रतम् दत्त्वैनं नयनं चक्रं विष्णवे नीललोहितः पस्पर्शचकराभ्यां वै सुशुभाभ्यामुवाचः वरदोऽहं वरश्रेष्ठवरान् वरय चेप्सितान् भक्त्या वशीकृतो नूनं त्वयाहं पुरुषोत्तम इत्युक्तो देवदेवेन देवदेवं प्रणम्यतम् त्वयि भक्तिर्महादेव प्रसीद वरमुत्तमम्। नान्यमिच्छामि भक्ता नामार्तयो नास्ति यत्प्रभो तच्छ्रुत्वा वचनं तस्य दयावान् सुतरां भवः पस्पर्श्य च ददौ तस्मै श्रद्धां शीतांशुभूषणः प्राह चैवं महादेवः परमात्मानमच्युतम् मयि भक्तश्च वन्द्यश्च पूज्यश्चैव सुरासुरैः भविष्यति न सन्देहो मत्प्रसादात् सुरोत्तमा यदा सती दक्षपुत्री विनिन्द्येव सुलोचना मातरं पितरं दक्षं भविष्यति सुरेश्वरी दिव्या हैमवती विष्णो तदा त्वमपि सुव्रता। भगिनीं तव कल्याणीं देवीं हैवमतीमुमां भगिनीं तव कल्याणीं देवीं हैमवतीमुमां नियोगाद्ब्रह्मणः साध्वीं प्रदास्यसि ममैव तां मत्सम्बन्धी च लोकानां मध्ये पूज्यो भविष्यसि मां दिव्येन च भावेन तदा प्रभृति शङ्करम् द्रक्ष्यसे च प्रसन्नेन मित्रभूतमिवात्मना। इत्युक्त्वान्तर्दधे रुद्रो भगवान् नीललोहितः जनार्दनोऽपि भगवान् देवानामपि सन्निधौ अयाचत महादेवं ब्रह्माणां मुनिभिः समं मया प्रोक्तं स्तवं दिव्यं पद्मयोनेः सुशोभनम् यः पठेच्छृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान् प्रतिनाम्नि हिरण्यस्य दत्तस्य फलमाप्नुयात् अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यै स्नापयेद्रुद्रं स्थाल्या वै कलशैः शुभैः। नाम्ना सहस्रेणानेन श्रद्धया शिवमीश्वरम् सोऽपि यज्ञसहस्रस्य फलं लब्ध्वा सुरेश्वरैः पूज्यो भवति रुद्रस्य प्रीतिर्भवति तस्य वै तथास्त्विति तथा प्राह पद्मयोनेर्जनार्दनम् जग्मतुः प्रणिपत्यैनं देवदेवं जगद्गुरुम् तस्मान्नाम्नां सहस्रेण पूजयेदनघोद्विजाः जपेन्नाम्नां सहस्रं च सयाति परमां गतिम्।
पटिक प्रतिपटकान्ते विरचित कलिमल शान्ते शिव शंकर जय कैलासपते भस्मोद्धूलित विग्रह क्षिप्र प्रभवदनुग्रह शिव शंकर जय कैलासपते गंगाधर पिंगल जट हृतशरणागत संकट शिव शंकर जय कैलासपते बालसुधाकर शेखर बाललसद्वैश्वानर शिव शंकर जय कैलासपते पद्मदलायत लोचना दृढ़भवबंधन मोचना शिव शंकर जय कैलासपते मंद मधुर हास वदना निर्जित दुर्लसित मदना शिव शंकर जय कैलासपते विलसद्विषधर कुंडल विनिहत दुर्जन मंडल शिव शंकर जय कैलासपते लेकात्रय शुभ कंधर लोकत्रितय धुरंधर शिव शंकर जय कैलासपते परशुभृगाभय वरकर बद्धनतावन परिकर शिव शंकर जय कैलासपते बहल विपुल वक्षस्थल कालत्रितय विनिश्चल शिव शंकर जय कैलासपते त्रिवलि स्थिति विलस दुदर लोकत्रितय पुरंदर शिव शंकर जय कैलासपते प्रावृत करिवर कृत्ते कृतनत विषय निवृत्ते शिव शंकर जय कैलासपते व्याघ्राजिन विहितांबर मुनिमानसर्षशंबर शिव शंकर जय कैलासपते सनकादिक वंद्य चरण दुस्तर भव सिंधु तरण शिव शंकर जय कैलासपते लालित बाल गजानन कलित महापितृकानन शिव शंकर जय कैलासपते सच्चिद्घन सुख सागर लीला पीत महागर शिव शंकर जय कैलासपते गिरिजाश्लिष्टार्धतनो कल्पित गिरिराजधनो शिव शंकर जय कैलासपते पंचवदन वृषगामिन् पंत विठल स्वामिन् शिव शंकर जय कैलासपते
शिवशङ्कर शिवशङ्कर जय कैलासपते शिवशङ्कर शिवशङ्कर जय कैलासपते आशावशादष्टदिगन्तराळे देशान्तरभ्रान्तमशान्तबुद्धिम् आकारमात्रादवनीसुरं माम् अकृत्यकृत्यं शिव पाहि शम्भो मांसास्थिमज्जामलमूत्रपात्र गात्राभिमनोज्जितकृत्यजालं मद्भावनं मन्मथपीडिताङ्गं मायामयं मां शिव पाहि शम्भो संसारमाया जलधिप्रवाह सम्मग्नमुद्भ्रान्तमशान्तबुद्धिं त्वत्पादसेवा विमुखं सकामं सुदुर्जयं मां शिव पाहि शम्भो इष्टानृतं भ्रष्टबनिष्टधर्मं नष्टात्मबोधं नयलेशहीनं कष्टारिषड्वर्गनिपीडिताङ्गं दुष्टोत्तमं मां शिव पाहि शम्भो वेदागमाभ्याससरसानभिज्ञं पादारविन्दं तव नार्चयन्तं वेदोक्तकर्माणि विलोपयन्तं वेदाकृते मां शिव पाहि शम्भो अन्यायवित्तार्जनसक्तचित्तम् अन्यासु नारीष्वनुरागवन्तम् अन्यान्नभोक्तारमशुद्धदेहम् आचारहीनं शिव पाहि शम्भो पुरात्ततापत्रयतप्तदेहं परां गतिं गन्तुमुपायवर्जं परावमानैकपरात्मभावं नराधमं मां शिव पाहि शम्भो पिता यथा रक्षति पुत्रमीश जगत् पितामत्त्वं जगतः सहायः कृतापराधं तव सर्वकार्ये कृपानिधे मां शिव पाहि शम्भो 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 कृपानिधे मां शिव पाहि शम्भो
चाम्पेय गौरार्धशरीरकाय कर्पूर गौरार्धशरीरकाय धम्मिल्लकाय च जटाधराय नमः शिवाय च नमः शिवाय। कस्तूरिका कुंकुमचर्चितायै चितारजः पुञ्जिविचर्चिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झनत्क्वनत् कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोधरश्यामलकुन्तलायै तटित्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालम् भूयात् सदा तस्य समस्तसिद्धिः।